ये आकाशवाणी दिल्ली है। लीजिए सुनिए माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद। मम प्रियाः देशवासिनः नमस्कारः। मन की बात कार्यक्रमे भवतां सर्वेषां स्वागतम्। जुलाई मासः अर्थात् प्रावृषः मासः, वृष्टेः मासः। विगतानि कतिपयानि दिनानि प्राकृतिकापद्भिः चिन्ता समस्याग्रस्तानि आसन्। यमुनां समेत्य अनेकासु नदीषु आगतेन जलप्लवेन अनेकेषु क्षेत्रेषु जनाः कष्टानि सम्मुखीकृतवन्तः। पर्वतक्षेत्रेषु भूस्खलनघटना अपि अभवन्। एतस्मिन् अवधौ एव देशस्य पश्चिमीये दिग्भागे कतिपयकालात् पूर्वं गुजरातवर्तीषु स्थानेषु बिपर्जॉय चक्रवातः अपि आगतः। परं सखायः सतीष्वपि एतासु आपत्सु वयं सर्वे देशवासिनः पुनरेकवारं प्रादर्शयन् यत् सामूहिकप्रयासस्य शक्तिः कीदृशी भवति। स्थानीयैः जनैः अस्माकं एनडीआरएफ इति राष्ट्रीय आपन्मोचन बलस्य कर्मिभिः स्थानीय प्रशासनानां जनैः अहोरात्रं यथापेक्षितम् एतादृशीनाम् आपदां साम्मुख्यं कृतम्। कस्याश्चिदपि आपदः सम्मुखीकरणाय अस्माकं सामर्थ्यस्य संसाधनानां च महती भूमिका भवति। परं सहैव अस्माकं संवेदनशीलता अथ च परस्परं सहयोगस्य भावना अपि तावती एव महत्वपूर्णा भवति। सर्वजनहिताय इत्येषा एव भावना भारतस्य परिचायिका अपि अस्ति, अथ च भारतस्य शक्तिः अपि। सखायः वृष्टेः एषः एव समयः वृक्षारोपणार्थं जलसंरक्षणार्थं चापि अत्यन्तं महत्वपूर्णः भवति। स्वतन्त्रतायाः अमृत महोत्सवावधौ निर्मितानां 60,000-अधिकानां अमृत सरोवराणाम् अपि सौन्दर्यम् अभिवृद्धमस्ति। अधुना इतोपि 50,000-अधिकानां अमृत सरोवराणां निर्माणकार्यं प्रचलति। अस्माकं देशवासिनः पूर्ण जागरूकतया दायित्वेन सह जलसंरक्षणाय नूतनान् प्रयासान् कुर्वन्तः सन्ति। स्मरन्तः स्युः तत्र भवन्तः कतिपयकालात् पूर्वम् अहं मध्यप्रदेशस्य शहडोलस्थलं गतवान् आसम्। तत्र मम मेलनं पकरिया ग्रामस्य वनवासिनीभिः भ्रातृभगिनीभिः सह अभवत्। तत्रैव ताभिः सह मदीया जलप्रकृतिसंरक्षणपरा चर्चा जाता। अनतिचिरम् एव ज्ञातं मया यत् पकरिया ग्रामस्य वनवासिन्यः भ्रातृभगिन्यः विषयम् एतम् अवलम्ब्य कार्यम् आरब्धवत्यः। अत्र प्रशासनस्य सहायतया जनैः प्रायः 100 कूपाः वृष्टिजलापूर्तेः संयन्त्ररूपेण परिवर्तिताः। वृष्टेः जलम् अधुना एतेषु कूपेषु प्रविशति, ततः च भूम्यां याति। एतेन क्षेत्रेऽस्मिन् जलस्तरः शनैः शनैः सम्यक् भविष्यति। अधुना सर्वैः ग्रामवासिभिः सम्पूर्णस्य क्षेत्रस्य प्रायः 800 कूपाः वृष्टिजलस्य उपयोगाय लक्ष्यीकृताः। एवं हि उत्साहवर्धकं वृत्तम् उत्तरप्रदेशतः समागतम्। कतिपयदिनेभ्यः पूर्वम् उत्तरप्रदेशे एकस्मिन् एव दिने 30 कोटिवृक्षाणाम् आरोपणस्य कीर्तिमानं रचितम्। एतस्य अभियानस्य आरम्भः राज्यशासनेन कृतः आसीत्। तत्रत्यैः निवासिभिः च पूर्णं कृतम्। एतादृशाः प्रयासाः जनप्रतिभागितया सहैव जनजागरणाय अपि बृहद् उदाहरणभूताः भवन्ति। इच्छामि यत् वयं सर्वे अपि वृक्षारोपणस्य जलसंरक्षणस्य च एतेषु प्रयासेषु सहभागिनः स्याम। मम प्रियाः देशवासिनः, एतस्मिन् समये श्रावणस्य पवित्रः मासः प्रवर्तते। सदाशिवमहादेवस्य साधनया आराधनया च सहैव श्रावणमासः हरितिमया उल्लासेन च सम्बद्धः भवति। अतएव श्रावणस्य आध्यात्मिकेन सह सांस्कृतिकदृशा अपि माहात्म्यं भवति। श्रावणस्य दोलनं, श्रावणस्य मेन्धी, श्रावणस्य उत्सवाः अर्थात् श्रावणमासस्य पर्यायभूतौ स्तः आनन्दोल्लासौ। सखायः अस्माकम् एतस्याः आस्थायाः एतासां परम्पराणां चापरः अपि कश्चन पक्षः विद्यते। अस्माकम् एतानि पर्वाणि परम्पराः च अस्मान् गतिशीलान् विदधति। श्रावणमासे शिवस्य आराधनायै अनेके भक्ताः कावड इति विशेष जलपात्रं स्वीकृत्य यात्रां कुर्वन्ति। श्रावणकारणेन एतेषु दिनेषु 12 ज्योतिर्लिङ्गेषु अपि प्रभूतमात्रायां श्रद्धालवः प्राप्नुवन्तः सन्ति। एतत् ज्ञात्वा अपि भवन्तः आनन्दिताः भवेयुः यत् काशीं गन्तॄणां संख्या अपि अत्यन्तं वर्धमाना अस्ति।
अधुना काश्यां प्रतिवर्षं 10 कोटितोप्यधिकाः पर्यटकाः प्राप्नुवन्तः सन्ति। अयोध्या, मथुरोज्जैन प्रभृतिषु तीर्थस्थलेषु आगन्तॄणां श्रद्धालूनां संख्या अपि तीव्रगत्या वर्धमाना अस्ति। एतेन लक्षशः निर्धनाः वृत्तिं प्राप्नुवन्तः सन्ति, तेषां जीवनयापनं जायमानमस्ति। एतत् सर्वं हि अस्माकं सांस्कृतिकस्य जनजागरणस्य परिणामः अस्ति। एतद् दर्शनार्थम् अधुना विश्वतः जनाः अस्माकं तीर्थक्षेत्रेषु आयान्ति। एवं प्रकारकस्य अमेरिका वास्तवस्य मित्रद्वयस्य विषये ज्ञातं मया। एते मित्रे कैलिफोर्निया इत्यतः श्री अमरनाथ यात्रायै आगते आस्ताम्। एताभ्यां विदेशातिथिभ्यां श्री अमरनाथ यात्रया सम्बद्धाः स्वामी विवेकानन्दस्य अनुभवाः कुत्रचित् श्रुताः आसन्। तच्छ्रुत्वा एते मित्रे तावतीं प्रेरणां प्राप्तवत्यौ येन स्वयं एते श्री अमरनाथ यात्रार्थम् आगते। भगवतः भोलेनाथस्य आशीर्वादं हि मन्वाते। भारतस्य एषा एव विशेषता अस्ति यत् सर्वान् अपि स्वीकरोति, सर्वेभ्यश्च यथायथं ददाति। एवं प्रकारेण एव फ्रांस देशीया महिला अस्ति शार्लोट् शोपा इति नामधेया। यदा अहं फ्रांस देशं गतवान् तदा एतां मिलितवान्। शार्लोट् शोपा योगाभ्यासिनी, योग प्रशिक्षिका चास्ति। तस्याः आयुः च 100 वर्षेभ्यः अपि अधिका। आयोः 100 वर्षाणि तया अतिक्रान्तानि। विगतेभ्यः 40 वर्षेभ्यः नित्यं योगाभ्यासं कुर्वती अस्ति। स्वीय स्वास्थ्यस्य अथ च 100 वर्षीयस्य जीवनस्य श्रेयः योगाय एव सा प्रददाति। सा विश्वे भारतस्य योग विज्ञानस्य अथ एतस्य शक्तेः प्रमुखा काचित् प्रचारिका एव संवृत्ता अस्ति। सर्वैः अपि इतः आत्मानं शिक्षणीयम्। वयं न केवलं स्वीयं रिक्थम् एव अङ्गीकुर्मः, अपि तु तत् दायित्वबोधपूर्वकं विश्वस्य समक्षमपि प्रस्तुयाम। मम प्रसन्नता अस्ति यत् एतादृशः एव प्रयासः एतादृशेषु दिनेषु उज्जैननगरे प्रचलति। अत्र समग्र देशस्य 18 चित्रकाराः पुराणाधृताः आकर्षिकाः चित्रकथा रचयन्तः सन्ति। एतानि चित्राणि बून्दी, नाथद्वारा, पहाड़ी, अपभ्रंश इत्येताभिः विशिष्टाभिः अनेक शैलीभिः रचयिष्यन्ते। एतानि उज्जैन नगरस्य त्रिवेणी संग्रहालये प्रदर्शितानि भविष्यन्ति। अर्थात् कतिपयानां दिनानाम् अनन्तरं यदा भवन्तः उज्जैन नगरीं गमिष्यन्ति तदा महाकाल महालोक इत्यनेन सह इतोपि एकस्य दिव्यस्थानस्य दर्शनं करिष्यन्ति। सखायः उज्जैन नगरे निर्मीयमाणानां चित्राणां विषये वदन् अहम् एकम् इतोपि विशिष्टं चित्रं स्मरन् अस्मि। एतच्च चित्रम् अस्ति राजकोटस्य कलाकारेण प्रभातसिंह मोडभाई बरहाट इत्यनेन निर्मितम्। वस्तुतः एतत् चित्रं छत्रपतेः वीर शिवाजी महाराजस्य जीवन प्रसंगे आधारितम् अस्ति। चित्रकारेण प्रभातभाई इत्यनेन दर्शितं यत् छत्रपति शिवाजी महाराजः राज्याभिषेकस्य अनन्तरं स्वीयायाः कुलदेव्याः तुलजामातुः दर्शनार्थं गच्छन् आसीत् तदा कीदृशी स्थितिः आसीत्। स्वपरम्पराः रिक्तानि च सजीवं स्थापयितुं ताः अस्माभिः संरक्षणीयानि, तानि जीवितव्यानि, आगामी सन्ततिभ्यश्च शिक्षणीयानि। अहं प्रसन्नः अस्मि यत् अद्यत्वे अस्यां दिशि अनेके प्रयासाः जायन्ते। मम प्रियाः देशवासिनः, बहुधा यदा वयम् इकोलॉजी, फ्लोरा, फौना, बायोडाइवर्सिटी इत्येतान् शब्दान् शृणुमः तदा कतिपयजनाः मन्वते एते तु विशेष विषयाः सन्ति, एतत् सम्बद्धानां विशेषज्ञानां विषयाः सन्ति। परं नास्ति एवं। यदि वयं प्रकृतिम् इच्छामः तर्हि स्वकीयैः लघुप्रयासैः अपि किमपि कर्तुं शक्नुमः। तमिलनाडुराज्ये वारावल्ली इत्यतः एकः सहयोगी अस्ति सुरेश राघवन महोदयः। राघवन महोदयाय चित्रकला अत्यन्तं रोचते। भवन्तः जानन्ति चित्रकला कैन्वस इति पटल सम्बद्धं कार्यमस्ति। परं राघवन महोदयेन विनिश्चितं यत् सः स्वकीय चित्रकला द्वारा वृक्षाणां, पादपानां, जीवजन्तूनां च सूचनाः संरक्षिष्यति। सः विभिन्नानां फ्लोरा इत्यस्य, फौना इत्यस्य च चित्राणि रचयित्वा तत्सम्बद्धाः सूचनाः सङ्गृह्णाति। एतावता लुप्यमानानाम् अनेकासां चटकानां, पशूनां ऑर्चिड्स इत्येतेषां चित्राणि निर्मितवान्। कलायाः माध्यमेन प्रकृतिसेवायाः एतत् अद्भुतं किञ्चन उदाहरणमस्ति। मम प्रियाः देशवासिनः, अद्याहं भवतः सर्वान् रोचकं विषयमपि विज्ञापयितुम् इच्छामि। कतिपयदिनेभ्यः पूर्वं सामाजिक सञ्चारमाध्यमेषु अद्भुतम् आचरणं दृष्टिं गतम्।
अमेरिकादेशेन आस्माकीनाः शताधिकाः दुर्लभाः प्राचीनाः च कलाकृतयः प्रत्यर्पिताः इत्येतत् वृत्तं यदा समक्षम् आगतं तदनन्तरं सामाजिकसञ्चारमाध्यमेषु एतासां कलाकृतीनां विषये महती चर्चा अभवत्। युवसु स्वीयं रिक्थजातं प्रति गर्वभावः दृष्टः। भारतं प्रत्यागताः एताः कलाकृतयः सार्ध-200 आरभ्य सार्ध-200 यावत् प्राचीनाः सन्ति। भवन्तः एतद् ज्ञात्वा अपि प्रसन्नाः भविष्यन्ति यत् एतेषां दुर्लभचित्राणां सम्बन्धः देशस्य विभिन्नैः क्षेत्रैः सह अस्ति। एताः कलाकृतयः टेराकोटा इति विशेषमृत्तिकया पाषाणैः धातुभिः काष्ठादीनां च प्रयोगैः निर्मिताः सन्ति। एतासु कतिपयाः कलाकृतयः तु आश्चर्यं जनयन्ति। भवन्तः यदि एतान् द्रक्ष्यन्ति तर्हि आश्चर्यान्विताः एव भविष्यन्ति। एतासु कलाकृतिषु 11 शताब्दस्य सुन्दरी बालुकाश्म निर्मिता कलाकृतिः अपि अस्ति दर्शनार्थम्। एषा नृत्यन्त्याः अप्सरसः कलाकृतिः अस्ति यस्याः सम्बन्धः मध्यप्रदेशेन वर्तते। चोलयुगकालीनाः अनेकाः मूर्तयः अपि एतासु सम्मिलिताः भवन्ति। देव्याः मुरुगन् भगवतः च प्रतिमाः तु 12 शताब्दस्य सन्ति। इमाः च तमिळ्नाडुराज्यस्य वैभवशालिन्या संस्कृत्या सम्बद्धाः वर्तन्ते। भगवतः गणेशस्य प्रायः 1000 वर्ष प्राचीना कांस्य प्रतिमा अपि भारताय प्रत्यर्पिता अस्ति। ललितासने विराजमानयोः उमामहेश्वर्योः मूर्तिः 11 शताब्दस्य अस्ति इति कथ्यते, यस्याम् एतौ नन्दीश्वरे आसीनौ स्तः। पाषाणैः निर्मितं जैनतीर्थङ्कर मूर्तिद्वयम् अपि भारतं प्रत्यागतम्। भगवतः सूर्यदेवस्य प्रतिमाद्वयम् अपि भवतां मनः हरिष्यति। एतयोः प्रतिमयोः एका तु बालुकाश्म निर्मिता अस्ति। प्रत्यर्पितवस्तुषु काष्ठनिर्मितं किञ्चन बृहत् फलकम् अपि अस्ति यत् समुद्रमन्थनकथां विज्ञापयति। 16 शताब्दस्य 17 शताब्दस्य वा एतस्य फलकस्य सम्बन्धः दक्षिणभारतेन वर्तते। सखायाः अत्र अत्यन्तम् अल्पानि एव नामानि मया स्वीकृतानि, परं सूची तु अत्यन्तं दीर्घा अस्ति। अहम् अमेरिका प्रशासनं प्रति कृतज्ञतां प्रकटयामि येन अस्माकं बहुमूल्यम् एतत् रिक्थजातं प्रत्यर्पितम्। 1600-2000 अथ च 21-2000 वर्षे अपि यदा मया अमेरिकादेशस्य यात्रा कृता आसीत् तदा अपि अनेकाः कलाकृतयः भारताय प्रत्यर्पिताः आसन्। मम विश्वासः अस्ति यत् एतैः प्रयासैः अस्माकं सांस्कृतिकरिक्थानां चौर्यावरोधने देशस्य जागरूकता वर्धिष्यते। एतेन अस्माकं समृद्धेन रिक्थेन सह देशवासिनाम् आत्मीयता इतोपि सुदृढा भविता। मम प्रियाः देशवासिनः, देवभूमेः उत्तराखण्डस्य काश्चन मातरः भगिन्यश्च मत्कृते यानि पत्राणि लिखितवत्यः तानि मां भावुकं कुर्वन्ति। ताभिः स्वीयपुत्राय स्वीयभ्रात्रे च सुबहु आशीर्वादः दत्तः। ताः लिखितवत्यः यत् ताः न कदापि कल्पितवत्यः यत् अस्माकं सांस्कृतिकरिक्थरूपेण स्थितं भोजपत्रं तासाम् आजीविकायाः साधनमपि भवितुं शक्नोति। भवन्तः चिन्तयन्तः स्युः यत् किमेतत् विषये जातं वर्तते। सखायाः, मम कृते एतानि पत्राणि चमोलीमण्डलस्य नीतिमानेति उपत्यकायाः महिलाभिः लिखितानि सन्ति। एताः एव महिलाः गतवर्षस्य अक्टोबर् मासे मह्यं भोजपत्रे एकाम् अद्वितीयां कलाकृतिं प्रेषितवत्यः। अहमपि एतदुपहारम् अधिगम्य अतीवाभिभूतः सञ्जातः। वस्तुतस्तु पुराकालादेव भोजपत्रेषु अस्माकं शास्त्राणि ग्रन्थाः च संरक्ष्यमाणाः सन्ति। महाभारतमपि एतेष्वेव भोजपत्रेषु लिखितमासीत्। अद्य देवभूमेः एताः महिलाः एतैरेव भोजपत्रैः अतीव शोभनाः कलाकृतीः स्मारिकाश्च विरचयन्ति। माणाग्रामस्य यात्रावसरे मया अयम् अद्भुत प्रयासः प्रशंसितः। मया देवभूमिम् आगच्छन्तः पर्यटकाः आहूताः आसन् यत् ते अत्रत्य यात्रावधौ यथासम्भवं स्थानीयान् उत्पादान् क्रीणन्तु। एतस्य महत् प्रभावः अत्रानुभूयते। अद्यत्वे अत्रागम्यमानाः तीर्थयात्रिणः भोजपत्रस्य उत्पादान् बहु प्रशंसन्ति, उत्तममूल्येन च क्रीणन्ति। भोजपत्राणाम् एषा प्राचीनपरम्परा उत्तराखण्डस्य महिलानां जीवनेषु सुखसौभाग्यस्य नूतनवर्णानि पूरयति। अहमेतत् ज्ञात्वापि अतीव प्रसन्नोऽस्मि यत् भोजपत्राणां नूतनोत्पादानां निर्माणार्थं राज्यसर्वकारः महिलाभ्यः प्रशिक्षणमपि उपकल्पयति।
राज्य सर्वकारेण भोजपत्राणां दुर्लभ प्रजातीनां संरक्षणार्थम् अभियानमपि आरब्धमस्ति। यानि क्षेत्राणि पूर्वं देशस्य अन्तिमप्रान्तरूपेण गण्यन्ते स्म तेषामधुना देशस्य प्रथमग्रामत्वेन विकासः सम्पाद्यते। एषः प्रयासः आत्मनः परम्परायाः संस्कृतेश्च संरक्षणस्य आर्थिकप्रगतेः चापि माध्यमः सञ्जायते। मम प्रियाः देशवासिनः, अस्मिन् समये मन की बात सन्दर्भे मया एतादृशानि अपि बहुसंख्यकानि पत्राणि लब्धानि, यैः मनसि बहु सन्तोषः जायते। एतानि पत्राणि ताभिः मुस्लिम महिलाभिः लिखितानि याः सद्येव हज तीर्थयात्रां सम्पाद्य प्रत्यागताः। तासाम् एषा यात्रा अनेकधा अतीव विशेषा वर्तत। एताभिः महिलाभिः हज तीर्थयात्रा मेहरम इति कमपि पुरुष सहचरं विनेव सम्पादिता अस्ति। तासां संख्या च 100 अथवा 50 मिता नैव अपितु 4,000 वर्तत। एतद्धि महत् परिवर्तनम् अस्ति। पूर्वं मुस्लिम महिलानां कृते मेहरम इति कमपि पुरुष सहचरं विनेव हज यात्रायाः अनुमतिः नैव आसीत्। अहं मन की बात माध्यमेन सऊदी अरब सर्वकाराय अपि हार्दिकीं कृतज्ञतां ज्ञापयामि। अथ च पुरुष सहचरं विनेव हज यात्रायै विशेषरूपेण महिला समन्वयिकाः नियुक्ताः आसन्। सखायः विगतेषु वर्षेषु हज यात्रानीतौ यानि परिवर्तनानि विहितानि तेषां प्रभुता श्लाघा विधीयते। अस्माकं मुस्लिम मातरः भगिन्यश्च अस्मिन् सन्दर्भे मह्यं सुबहु लिखितवत्यः। साम्प्रतम् अधिकाधिकाः जनाः हज यात्रायाः अवसरं प्राप्नुवन्ति। हज यात्रातः प्रत्यागतैः जनैः विशेषतः अस्माकं मातृभगिनीभिः पत्रलेखनेन यः आशीर्वादः मह्यं प्रदत्तः तत् स्वतः एव अतीव प्रेरणास्पदम् अस्ति। मम प्रियाः देशवासिनः, जम्मूकश्मीरे म्यूजिकल नाइट्स इति संगीतरात्रयः स्युः। उच्चक्षेत्रेषु बाइक रैली इति द्विचक्रयानाभियानानि वा, चण्डीगढे लोकल क्लब्स इति स्थानीयगोष्ठयः भवन्तु अथवा पञ्जाबराज्ये प्रभुताः स्पोर्ट्स ग्रुप्स इति क्रीडासमूहाः वा सन्तु, तेषां विषये श्रवणेन प्रतीयते यत् सर्वत्र मनोरञ्जनस्य साहसविषये च चर्चा जायते, परं वस्तुस्थितिः किञ्चित् भिन्ना वर्तते। एतानि आयोजनानि एकेन सामान्यप्रयोजनेन सम्बद्धानि सन्ति। एतच्च सामान्यकारणमस्ति मादकद्रव्याणि विरुध्य जागरूकताभियानम्। जम्मूकश्मीरस्य यूनाः मादकद्रव्येभ्यः परिकर्तुम् अनेके नूतनप्रयासाः दृश्यन्ते। अत्र म्यूजिकल नाइट्स इति संगीतरात्रि, बाइक रैलीज इति द्विचक्रायानाभियानसदृशाः कार्यक्रमाः चायोज्यन्ते। चण्डीगढे एनं सन्देशं प्रसारयितुं स्थानीयाः गोष्ठयः संयोजिताः सन्ति। एताः गोष्ठयः वादा VADA इति संगोष्ठीरूपेण ज्ञायन्ते। VADA इत्यस्य अर्थः विक्टरी अगेंस्ट ड्रग्स अब्यूज। पञ्जाबराज्ये बहवः क्रीडासमूहाः सङ्घटिताः सन्ति ये शारीरसौष्ठवं प्रति ध्यानार्थं मादकद्रव्यव्यसनाच्च मोक्षार्थं जागृत्यभियानानि चालयन्ति। मादकद्रव्यासक्तिं विरुध्य अभियाने यूनां वर्धमानं सहभागित्वम् अतीवम् उत्साहास्पदं वर्तते। एते प्रयासाः भारते मादकद्रव्यासक्तिं विरुध्य अभियानं बलवत्तरं कुर्वन्ति। यदि देशस्य भावी सन्ततयः संरक्षणीयाः तर्हि ताः मादकद्रव्येभ्यः नूनम् अपाकर्तव्याः। अनेनैव विचारेण 2020 वर्षे ऑगस्ट मासस्य 15 दिवसे नशामुक्तभारतम् इत्यभियानस्य आरम्भः विहितः। साम्प्रतम् एतेन अभियानेन 11 कोटिभ्यः अधिकाः जनाः संयोजिताः सन्ति। सप्ताहद्वयपूर्वमेव भारतेन मादकद्रव्याणि विरुध्य महत् कार्यजातं सम्पादितम्। मादकद्रव्याणां प्रायः 1.5 लाख किलोग्राम भारम् अधिगृह्य विनाशितम्। भारतेन 10 लाख किलोग्राम मादकद्रव्याणां ध्वंसस्य अद्वितीयं कीर्तिमानमपि स्थापितमस्ति। एतेषां मादकद्रव्याणां मूल्यं 12,000 कोटिरूप्यकेभ्यः अपि अधिकमासीत्। अहमस्मिन् उदात्ते व्यसननिवृत्त्यभियाने योगदानकर्तॄणां सर्वेषामपि प्रशंसां कर्तुम् इच्छामि। मादकद्रव्याणां व्यसनं न केवलं परिवारस्य अपितु समग्र समाजस्य कृते महती समस्या सञ्जायते। एतादृशे सति अस्य संकटस्य अन्त्यसमाधानार्थम् एतदावश्यकमस्ति यद् वयं सर्वे सम्भूय अस्यां दिशि अग्रे सरेम।
मम प्रियाः देशवासिनः, मादकद्रव्याणां यूनां च विषये चर्चां कुर्वन्नहं भवद्भ्यः मध्यप्रदेशस्य एकस्याः प्रेरणास्पदायाः यात्रायाः विषये अपि कथयितुम् इच्छामि। एषा प्रेरणादायिनी यात्रा लघु ब्राजीलस्य अस्ति। भवन्तः चिन्तयन्तः स्युः यत् मध्यप्रदेशे लघु ब्राजीलः कुतः आगतः। एषः एव विवर्तः अस्ति। अद्भुतस्य मध्यप्रदेशस्य शहडोल जनपदे बिचारपुराख्य एकः ग्रामः अस्ति। बिचारपुरः नाम लघु ब्राजीलत्वेन ज्ञायते। लघु ब्राजीलः अनेन कारणेन यतो हि अद्यत्वे एषः ग्रामः चरणकन्दुकक्रीडायाः उदीयमानः तारकः सञ्जातः। कतिपयसप्ताहपूर्वं यदाहं शहडोलनगरं गतवान् तदा मम मेलनं तत्र बहुभिः चरणकन्दुकक्रीडकैः समभवत्। तदा मया अनुभूतं यदस्मिन् विषये अस्माकं देशवासिनः, विशेषतश्च अस्माकं युवमित्राणि अवश्यं ज्ञातव्यानि। सखायः बिचारपुरग्रामस्य लघुब्राजीलत्वेन परिवर्तनस्य यात्रा सार्धद्विदशकपूर्वम् आरब्धा। तदा बिचारपुरग्रामः अवैधमद्यस्य कृते कुख्यातः मद्यानां वशीभूतः चासीत्। अनेन परिवेशेन महत्तमा हानिः अत्रत्यानां यूनां भवति स्म। पूर्वराष्ट्रियक्रीडकः प्रशिक्षकश्च रईस अहमदः एतेषां युवकानां प्रतिभाम् अभिज्ञातवान्। रईसस्य संसाधनानि तु बहूनि नैवासन्, परम् असौ पूर्णसमर्पणेन यूनां कृते चरणकन्दुकप्रशिक्षणं कर्तुम् आरब्धवान्। कतिपयवर्षेषु एव तत्र पादकन्दुकक्रीडा एतावती लोकप्रिया सञ्जाता यत् बिचारपुरग्रामस्य अभिज्ञानमेव पादकन्दुकेन संयुक्तं जातम्। साम्प्रतमत्र फुट्बाल् क्रान्ति नामकः एकः कार्यक्रमः अपि प्रचलति। अनेन कार्यक्रमेण युवानः अनया क्रीडया युज्यन्ते, तेभ्यः प्रशिक्षणं चोपपाद्यते। एषः कार्यक्रमः एतावत् सफलः जातः यत् बिचारपुरतः 40 राष्ट्रस्तरीयाः राज्यस्तरीयाः च क्रीडकाः उद्भूताः सन्ति। एषा फुट्बाल् क्रान्तिः अधुना सम्पूर्णे क्षेत्रे शनैः शनैः प्रसृता जायते। शहडोल जनपदे तत्समीपस्थेषु च क्षेत्रेषु 200,000 फुट्बाल् क्लब् इति पादकन्दुकसमूहाः सङ्घटिताः सन्ति। अत्रतः एतादृशा बहवः क्रीडकाः उद्भवन्ति ये राष्ट्रियस्तरे क्रीडन्ति। पादकन्दुकस्य बहवः पूर्वक्रीडकाः प्रशिक्षकाश्च अद्यत्वे अत्र युवभ्यः प्रशिक्षणं ददति। भवन्तः कल्पयन्तु, एकम् आदिवासी क्षेत्रं यत् अवैधमद्यस्य कृते ज्ञायते स्म, मादकद्रव्याणां कृते कुख्यातः अवर्तत, तदेव अधुना देशस्य फुट्बाल् नर्सरी इति सञ्जातमस्ति। एतेनेव उच्यते यत्र इच्छा भवति तत्र मार्गः उद्भवति। अस्माकं देशे प्रतिभानाम् अभावः नास्ति। यदि आवश्यकता अस्ति तर्हि तेषाम् अन्वेषणस्य, परिष्कारस्य च। तदनन्तरम् एते एव युवानः देशस्य नाम प्रकाशयन्ति, देशविकासस्य दिशामपि निर्धारयन्ति। मम प्रियाः देशवासिनः, स्वतन्त्रतायाः 75 वर्षाणां समाप्त्यवसरे वयं सर्वे पूर्णोत्साहेन अमृत महोत्सवम् आचरन्तः स्मः। अमृत महोत्सवकाले देशे प्रायः 2 लाख कार्यक्रमाणाम् आयोजनं विहितम्। एते कार्यक्रमाः विविधवर्णैः सज्जिताः, वैविध्यपूर्णाः चावर्तन्त। एतेषाम् आयोजनानाम् अन्यत् सौन्दर्यम् एतदपि अवर्तत यद् एतेषु प्रभूतसङ्ख्यासु युवानः भागं गृहीतवन्तः। अस्मिन् अवधौ अस्माकं युवानः देशस्य महापुरुषाणां विषये बहुपरिचयस्य अवसरम् अधिगतवन्तः। विगतानां कतिपयानां मासानां विषये एव वदामश्चेत् तर्हि जनसहभागस्य अनेके रोचकाः कार्यक्रमाः दृष्टिपथं समागताः। एतादृशः एव कार्यक्रमः दिव्याङ्गलेखकानां कृते आयोजितः लेखकसम्मेलनमिदम् आसीत्। एतस्मिन् अभिलेखसङ्ख्यायां जनाः भागं गृहीतवन्तः। तस्मिन् एव काले आन्ध्रप्रदेशस्य तिरुपतिनगरे राष्ट्रियसंस्कृतसम्मेलनस्य आयोजनं विहितम्। वयं सर्वे जानीमः यदस्माकम् इतिहासे दुर्गाणां कियत् महत्त्वम् अवर्तत। दुर्गसम्बद्धानां कथानां प्रदर्शकं किले और कहानियाँ इति दुर्गाः कथा च नामकम् एकम् अभियानं जनेभ्यः अतीव रोचितम्। सखायः यदा सम्पूर्णे देशे अमृत महोत्सवस्य आरम्भः जायते तदा च ऑगस्ट मासीयः 15मितः दिवसः आसन्नः एव अस्ति। तदा देशे अपरम् अन्यतमाभियानम् आरभ्यमानमस्ति। हुतात्मनां वीरवीराङ्गनानां सम्मानार्थं मेरी माटी मेरा देश इत्यभियानम् आरप्स्यते।
अस्यान्तर्गतम् अस्माकम् अमर हुतात्मनां स्मृतौ देशे सर्वत्र अनेके कार्यक्रमाः आयोजिताः भविष्यन्ति। एतेषां महापुरुषाणां स्मृतौ देशस्य लक्षशः ग्रामपञ्चायतेषु विशेष शिलालेखाः स्थापिताः भविष्यन्ति। अस्मिन् अभियाने सम्पूर्णदेशे अमृतकलशयात्रायाः आयोजनमपि भविष्यति। इयम् अमृतकलशयात्रा देशस्य प्रत्येकं कोणात् 500-700मितेषु कलशेषु मृत्तिकाम् आदाय देशस्य राजधानीं दिल्लीं प्राप्स्यति। एषा यात्रा देशस्य विभिन्नभागेभ्यः पादपारोपानपि आनेष्यति। 500-700मितेषु कलशेषु आनीतया मृत्तिकया पादपैश्च राष्ट्रिययुद्धस्मारकं निकषा अमृतवाटिकायाः निर्माणं करिष्यते। इयम् अमृतवाटिका एक भारतं श्रेष्ठ भारतम् इत्यस्य अपि भव्य प्रतीकं भविष्यति। मया गतवर्षे रक्तदुर्गात् अमृतकालस्य अग्रिमाणां 25 वर्षाणां कृते पञ्चप्राणानां विषये चर्चा विहिता आसीत्। वयं मेरी माटी मेरा देश इत्यभियाने भागं गृहीत्वा एतेषां पञ्चप्राणानां पूरणार्थं शपथमपि स्वीकरिष्यामः। भवन्तः अपि देशस्य पवित्रभूमेः मृत्तिकां हस्तौ निधाय शपथग्रहणं कुर्वन्तः सेल्फी इति स्वाङ्कितचित्रं yuva.gov.in इत्यत्र अवश्यं स्थापयन्तु। गतवर्षे स्वातन्त्र्यदिवसावसरे यथा समग्र देशः हर घर तिरंगा इत्यभियानस्य कृते एकीभूतः आसीत्, तथैव अस्मिन् कालेपि अस्माभिः प्रत्येकं गृहे त्रिरङ्गोत्तोलनं कर्तव्यमस्ति। एषा च परम्परा निरन्तरं सन्धारणीया। एतैः प्रयासैः वयं स्वकर्तव्यं ज्ञास्यामः। देशस्य स्वतन्त्रतायै विहितानि असङ्ख्यकानि बलिदानानि बोधयिष्यामः। स्वतन्त्रतायाः मूल्यस्य अभिज्ञानं चापि विधास्यामः। एतेन प्रत्येकं देशवासिना एतेषु प्रयासेषु सहभागम् अवश्यं करणीयम्। मम प्रियाः देशवासिनः, अद्य मन की बात इत्यत्र एतावदेव। कतिपयेषु एव दिनेषु वयम् ऑगस्ट मासस्य 15 दिनाङ्के स्वतन्त्रतायाः महत्पर्वणः सहभागिनः भविष्यामः। देशस्य स्वतन्त्रतायै हुतात्मनां स्मरणं सर्वदा कर्तव्यम्। अस्माभिः तेषां स्वप्नानां साकारीकरणाय दिवारात्रौ कार्यं कर्तव्यमस्ति। मन की बात प्रसारणं देशवासिनाम् एनमेव परिश्रमं सामूहिक प्रयासं च सम्मुखीकर्तुं माध्यमत्वेन प्रवर्तते। आगामिनि क्रमे कैश्चित् नूतनैः विषयैः सहैव भवद्भिः साकं पुनर्मेलनं भविष्यति। कोटिशो धन्यवादाः। नमस्कारः। अभी आप माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद सुन रहे थे। ये कार्यक्रम आकाशवाणी के दिल्ली केंद्र से प्रसारित किया गया।